श्रीवेङ्कटेशस्तोत्रम्। वेङ्कटेशो वासुदेवः प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणो अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवैस्तुतो हरिः श्रीनरसिंहो महासिंहः सूत्रकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयक्रुद्धयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवास श्रीनिवासश्रियपतिः अच्युतानन्तगोविन्दो विष्णुवेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णुमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते। राजद्वारे पटे घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगातो मुच्यते रोगात् दग्धो मुच्यते बन्धनात्। यद्यदिष्टतमं लोके तत्प्राप्नोत्य संशयः। ऐश्वर्यं राजसं ज्ञानं भक्तिमुक्तिफलप्रदं विष्णुलोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया समोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिनि श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमो देवो न भूतो न भविष्यते। एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम्। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेशस्तोत्रम्।